हरि ओम् नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्ष्यायाः 41तमं दिनम्। अत्र खरिच इत्यस्मात् परं सूत्रमेतत्। अत्र वा अवसाने पदद्वयं तत्र वर्तते। वा अत्र विकल्पार्थम् अव्ययम्। अत्र एतत् कार्यं वैकल्पिकम् इति सूच्यते। पुनः अवसाने तन्नाम विरामे इति अर्थः। इदानीं खरिच तन्नाम यत्र यत्र वर्णः खर्वर्णात् पूर्वं भवति तदानीं तत्र चरादेशः भवति इति ज्ञातं। तत्र खर्वर्णः संहितायां खर्वर्णः यत्र भवति तत्र चरादेशः भवति। परन्तु यत्र खर्वर्णः नास्ति परन्तु अवसानम् अस्ति, तन्नाम विरामः अस्ति, तन्नाम स्पेस् अस्ति, तत्र वावसाने इत्यनेन विकल्पेन चरादेशः भवति इति अर्थः। अत्र उदाहरणम् अग्रे पश्यामः। अत्र पश्यन्तु, झल् वर्णः अस्ति, छर् वर्णः। अत्र झल् वर्णः अस्ति, ततः परं वस्तुतः विरामः यत्र भवति तत्र चरादेशः भवति। अतः कुत्र चरादेशः भवति? झल् वर्णात् परं खर् वर्णः भवति तत्र नित्यं चरादेशः भवति। यत्र झल् वर्णात् परं विरामः भवति तत्र विकल्पेन चरादेशः भवति। एवं नियमद्वयं स्मर्तव्यम् अत्र। इदानीं साक्षात् उदाहरणानि वयं पश्यामः। अत्र रामात् इति एकमेव पदमस्ति इति चिन्तयन्तु। तत्र रामात् इति पदमस्ति। तत्र वस्तुतः रामात् इति तकारान्तं शब्दरूपं। पुनः जष्टुवं भवति, तत्र पदान्तजष्टुवम्। अतः रामाद् इति दकारः भवति। ततः परं साक्षात् चर्तुवं भवति वावसाने इत्यनेन। अत्र रामात् इत्यस्मात् परं विरामः, रामाद् इति उक्त्वा कश्चन कालः तत्र वर्णस्य उच्चारणं तत्र न भवति ततः परम्। अतः तत्र विरामः अस्ति। अतः चर्तुवं विकल्पेन भवति। अतः रामात् इति चर्तुवे कृते रामात् इति वर्गप्रथमः भवति। इदानीं रूपद्वयं भवति, रामात् इति रूपद्वयम्। अत्र स्मर्तव्यं, रामात् इत्येतत्तु नित्यं रूपं, रामात् इत्येतदेव वैकल्पिकं रूपम्। किमर्थम्? अत्र चर्तुवं तु विकल्पेन एव भवति। अतः प्रायशः वयम् अस्माभिः पठितं स्यात् रामात् / रामाद् इति। वस्तुतः रामाद् इत्येव तत्र नित्यं भवति, रामात् इति विकल्पेन भवितुमर्हति। अग्रिमम् उदाहरणं, गृहात् स्पेस् गच्छति। अत्र गृहात् गच्छति। अत्र पश्यन्तु, पुनः सा एव प्रक्रिया अत्र भवति। गृहात् इति पदान्तजष्टुवं, ततः परं विकल्पेन चर्तुवं भवति। अतः गृहात् गच्छति। अतः रूपद्वयं भवति। अतः प्रयोगद्वयमपि साधुः एव भवति। अतः गृहात् गच्छति, गृहात् गच्छति, एवं रूपद्वयमपि साधुः एव। परन्तु यत्र पदद्वयं मेलयित्वा वयं वदामः, लिखामः, तत्र अवश्यं तत्र जष्टुवं भवति। यत्र वयं मध्ये कञ्चित् विरामं दद्मः तदानीं तु विकल्पेन रूपद्वयं भवितुमर्हति। गृहात् गच्छति, गृहात् गच्छति, द्वयमपि साधुः एव। अनन्तरम् अग्रिमम् उदाहरणं, सरित् प्रवहति। अत्र पुनः सरित् प्रवहति मध्ये विरामः अस्ति। अतः पदान्तजष्टुवं भवति, सरिद् प्रवहति। ततः परं विकल्पेन चर्तुवं भवति, सरित् प्रवहति। अतः रूपद्वयं भवति, सरिद् प्रवहति, सरित् प्रवहति। प्रायशः अस्माभिः बहुभिः एतादृशं चिन्तितं स्यात्, अत्र सरित् प्रवहति इत्येव भवेत्, सरिद् प्रवहति इति असाधु इति। तथा नास्ति। यत्र विरामः मध्ये भवति तत्र सरिद् प्रवहति इत्येतदपि साधुरूपमेव। तथा अस्माभिः बहुभिः पुनः चिन्तितं, गृहात् गच्छति, तत्र चर्तुवं नैव भवति इति वयं प्रायशः चिन्तितवन्तः स्याम। परन्तु
अनेन तत्र विकल्परूपद्वयं भवति. अतः गृहात् गच्छति गृहात् गच्छति द्वयमपि साधु. तथा सरित् प्रवहति सरित् प्रवहति. परन्तु यत्र संहिता भवति तत्र चर्त्वं न भवति. तत्र सरित् प्रवहति इत्येव तत्र वर्गप्रथमः भवति. तद्वदेव अत्र पुनः तत्र सरित् प्रवहति तत्र वर्गप्रथमः कथं भवति इति चेत् खरिच इत्यनेन भवति. तत्र खरिच एतत् कार्यं तु नित्यं भवति इत्यनेन तत्र एकमेव रूपं. तत्र सरित् प्रवहति इत्येतत् यदि मध्यस्थन किञ्चित् रूपं पुनः तत्र अग्रे तस्य वर्गप्रथमः नित्यं भवति खरिच इत्यनेन. परन्तु यत्र विरामः भवति तत्र रूपद्वयं भवति. अनन्तरं तद् गृहम् एतदपि अस्माभिः बहुवारं चिन्तितं किम् इति. तद् गृहमिति वर्गतृतीयः एव भवेत् इति. तथा नास्ति. यत्र विरामः भवति तत्रापि रूपद्वयं भवति. अतः तत् गृहं तद् गृहं द्वयमपि साधु एव. परन्तु यदि भवता अथवा अस्माभिः तत्र तत् गृहम् इति संहितया उच्यते तद् दोषाय भवति. अस्तु, एतत् सम्यक् अवगतमिति मन्ये. एतेन तत्र चर्त्वप्रकरणं समाप्यते. खरिच तथा वावसाने. अत्र प्रश्नाः सन्ति वा? महोदय, अत्र पदस्य अन्तिम अक्षरम् अल् अस्ति, पदस्य आरम्भ अक्षरमपि अल् अस्ति. अत्र संयोगं न भवति वा? उदाहरणे भवान् अवसाने अत्र चत्वं भवति इति पश्यतु महोदय. गृहात् गच्छति. अत्र तकारस्य गकारस्य संयोगं न भवति वा? पूर्वं वयम् अर्धमात्रकाल न्यूनम् अत्र व्यवधानं भवति चेत् संयोगं भवति इति वयं पूर्वं पठितवन्तः. तथैव अक्षरम् अनन्तरम् अन्य अल् अक्षरमपि मिलित्वा यत्र अर्धमात्रकाल व्यवधानं न्यूनं भवति चेत् संहिता भवति, संयोगं भवति इति निर्वचनं वयं ज्ञातवन्तः. परन्तु इदानीं भवान् चत्वसन्धि भवति इति अन्य नियमं न अत्र गृहात् गच्छति तत्र मध्ये विरामः अस्ति. तन्नाम तत्र अर्धमात्रायाः अधिकः कालः अस्ति इति अर्थः. इट्स् अ लिटरल स्पेस इन् द गृहात् स्पेस गच्छति. तत्र संयोगः नास्ति, तत्र विरामः एव भवति. न ऊहा नास्ति. अत्र वस्तुतः तत्र स्पेस अस्ति. स्पेस अस्ति तर्हि तत्र संहिता नास्ति. यदि संहिता नास्ति तर्हि चर्तुं विकल्पेन भवति. यत्र संहिता भवति तत्र चर्तु अवकाशे सति नित्यं भवति चर्त्वम्. पदस्य मध्ये संहिता वा संयोगं वा भवति, परन्तु पदस्य अन्यपदस्य मध्ये विरामम् अर्धमात्रकाल उपरि एव भवति इति न तथा नास्ति. पुनः पदयोः मध्ये अपि वक्तुरिच्छा एव विवक्षानुसारमेव भवति. यदि वक्ता योजयित्वा वक्तुमिच्छति तदानीं तत्र संहिता. यत्र वक्ता पृथक् वक्तुमिच्छति तत्र विरामः. इदानीम् एतादृशं वक्तुं शक्नुमः खलु. गृहात् किञ्चित् कालानन्तरं गच्छति इति वक्तुं शक्नुमः. तत्र विरामः वस्तुतः विरामः एव दृश्यते अस्माभिः. See, just now she was asking a question in that connection. Why that for tat griham you have the plus there? स दोषः तत्र प्लस् न स्थापनीयमासीत्, स्पेस् स्थापनीयमासीत्. मया तत्र प्लस् इति स्थापितम्. It's the same, no, for all. आमां समानमेव. So for everything virama will be there. आम्, अत्र सर्वत्र विरामः अस्ति. आम्. No, that Chatvam row, I am telling about Chatvam row. सर्वत्र विरामः अस्ति. अत्र तत् प्लस् गृहं तत्र विरामः एव.
Okay. Another point I want to ask is that what is the significance of that? In one of the previous slides, you used numbers 1, 2, 3, 4. What is the significance along with the varna? वर्ग प्रथमः वर्ग द्वितीयः वर्ग तृतीयः वर्ग चतुर्थः. अनन्तरं कदा नित्यं भवति पुनरेकवारं वदतु. अस्तु यत्र यत्र संहिता भवति तत्र खर् वर्णः यदा भवति तदानीं चर्तुवं नित्यं भवति. यत्र संहिता अस्ति तर्हि खरिच इत्यनेन खर् वर्णे परे चर्तुवं नित्यं भवति. उदाहरणं सरित् प्रवहति इत्येतदेव स्वीकुर्मः. तत्र यदि मध्ये विरामः नास्ति, सरित् प्रवहति इति योजयित्वा लिखामः, तथा योजयित्वा वदामश्चेत् तत्र संहिता अस्ति. यत्र संहिता अस्ति तर्हि तत्र खरिच इत्यनेन तत्र पकारः खर्वर्णः अस्ति, अतः खरिच इत्यनेन तत्र चर्तुवं नित्यं भवति. अतः तत्र एकमेव रूपं सरित् प्रवहति इत्येवं. परन्तु यत्र विरामः अस्ति तन्नाम वाक्यस्य अन्ते वा अथवा पदयोः मध्ये वा कश्चन कालः विरामः भवति चेत् तदानीं तत्र वावसाने इत्यनेन विकल्पेन तत्र चर्तुवं भवति. अत्र एकं स्मर्तव्यम्, अत्र विकल्पेन यत् चर्तुवं भवति तत्र परवर्णस्य अत्र विरामात् परं यः कोऽपि वर्णः वा भवतु, तत्र मृदुव्यञ्जनं वा कर्कशव्यञ्जनं वा ऊष्मव्यञ्जनं वा अथवा स्वर अक्षरं वा किमपि भवतु, तद् वयं न पश्यामः. विरामात् परं यः कोऽपि वर्णः भवतु तं वर्णम् उपेक्ष्य यदि विरामः अस्ति चेत् विरामात् पूर्वं यदि झल् वर्णः अस्ति चेत् तस्य चर्तुवं भवति. परन्तु तत् चर्तुवं विकल्पेन भवति. अतः विरामः अस्ति चेत् विकल्पेन, विरामः नास्ति चेत् खरिपरे नित्यं चर्तुवं भवति. अस्तु, अग्रे श्रूयते वा? आम्. तत्र विरामावसानं लिखितमस्ति. अत्र विरामावसानं संज्ञासूत्रम् अस्ति. न तत्र परिवर्तनीयं. वावसाने इति लेखनीयम् उपरि. वावसाने उदाहरणानि. आम्, वावसाने तस्य सूत्रस्य उदाहरणानि इमानि. विरामावसानं संज्ञासूत्रम् अस्ति. अस्तु महोदय, धन्यवादः. इट्स् अ कापी पेस्ट एरर्. अत्र गृहात् गच्छति, अत्र विरामः अस्ति चेत् गृहात् गच्छति वा? विरामः अस्ति रूपद्वयं, गृहात् गच्छति, गृहात् गच्छति. विरामः नास्ति चेत् एकमेव रूपं. परन्तु गृहात् प्रथमतकारः नित्यमस्ति वा? तत्र विरामः अस्ति? न, विरामः अस्ति चेत् विकल्पेन भवति, रूपद्वयं भवति, नित्यं न भवति. सम्यक् न जानामि महोदय. अत्र अहं भवान् उक्तवान् यत्र सरित् प्रवहति, अत्र विरामः अस्ति चेत् सरित् प्रवहति इति वक्तुं शक्नुमः. परन्तु अत्र संहिता अस्ति चेत् तत्र सरित् प्रवहति इति वक्तव्यम् इति अहं जानामि. सम्यक् वा? एकनिमिषम्, आर् यु गेटिङ्ग् इट्? सो गृहात् गच्छति, यत्र मध्ये विरामः भवति चेत् तत्र रूपद्वयं भवति वावसाने इत्यनेन. गृहात् गच्छति, गृहात् गच्छति. यत्र गृहात् गच्छति मध्ये विरामः नास्ति, संहिता अस्ति चेत् यत्र योजयित्वा लिखामः तत्र एकमेव रूपं गृहात् गच्छति. तत्र गृहात् गच्छति एतादृशं न लेखनीयं. तत्र वावसाने इत्यनेन विकल्पेन कार्यं न भवति. अवगम्यते वा? अवगच्छामि. परन्तु अत्र गृहात् गच्छति यदि प्रथम उदाहरणमस्ति, तत्र वाक्यद्वयमस्ति, गृहात् गच्छति, गृहात् गच्छति. गृहात् गच्छति विकल्पेन भवति वा? गृहात् गच्छति विकल्पेन भवति वा? अत्र विकल्पेन, एतत् विकल्पेन भवति. गृहात् स्पेस् गच्छति, यतः अत्र चर्तुवमेव विकल्पेन भवति खलु. अत्र चर्तुवकार्यमेव विकल्पिकम्. अस्तु अस्तु महोदय, धन्यवादः. स्पष्टम् इदानीं. नमस्ते महोदय. नमस्ते. अत्र
इदानीं गृहात् आगच्छति इति अस्माभिः विकल्पेन विरामं कृत्वा वक्तुं शक्यते वा? आम्, शक्यते। एतादृशं स्वीकरोतु। एतादृशं भवति। अस्तु महोदय, यदि संयुक्ता भवति गृहात् आगच्छति अत्र द्रष्टुं भवति, नो चेत् अवसाने गृहात् आगच्छति। इदानीं तत्र संहिता अस्ति इति चिन्तयन्तु, कथं भवति प्रक्रिया। एतादृशम् अस्ति चिन्तयन्तु। तत्र गृहात् आगच्छति इति जलां जशोन्ते इत्यनेन जष्टुं भवति। ततः परं खरिच इत्यनेन अत्र भवति वा कार्यं न भवति। किमर्थम्? अत्र खर्वर्णः नास्ति। पुनः तत्र विरामः अस्ति वा? विरामः नास्ति। अतः वावसाने इत्यनेन अपि कार्यं न भवति। अतः रूपम् एतादृशमेव भवति। अतः अन्ते किं भवति? गृहादागच्छति इति भवति। तत्र एकमेव रूपम्। महोदय, पुनः मम संशय, अन्तिमशब्दः गृहादागच्छति। अत्र गृहाद् आगच्छति, दकारस्य आकारस्य संहितायां गृहादागच्छति इति भवान् कृतवान्। संहिता अस्ति चेत् चत्वं कर्तुम् अर्हति इति वयं पूर्वं ज्ञातवन्तः। अतः पुनः न संहिता अस्ति चेत् खर्वर्णः अस्ति चेदेव संहिता भवति। अत्र आकारः खर्वर्णः नास्ति। अतः पदान्तचष्टुमेव भवति। अतः गृहात् इत्यस्य गृहाद् इति दकारः भवति। ततः परं चर्तुं न भवति। अतः साक्षात् योजयित्वा गृहादागच्छति इति रूपम्। अस्तु, धन्यवादः। वयं पुनः मिलिष्यामः।